यस्य ज्ञानदया सिन्धोरगाधस्याङ्घागुणाः सेव्यतामक्षयो धीराः श्रियजामृताय च। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गते पाठे यद् पठितं तद् एकवारं स्मरामः। वयं तावत् अमरकोशः इति कोशग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। अस्माकं क्रमे नवपञ्चाशः पाठः गतपाठः प्रवृत्तः। षष्टितमश्च श्लोकः। तत्र रक्षसां कानिचन नामानि अथवा राक्षसनामानि पठितानि। रात्रिञ्चरो रात्रिचरः, कर्वूरो निकषात्मजः, यातु धानः पुण्यजनो नैरृतो यातु रक्षसी इति। ततः इदानीम् अस्माभिः पञ्च वरुणस्य नामानि पठनीयानि सन्ति। ततः वातस्य 20 नाम्नाम् आरम्भः करणीयः वर्तते। तदर्थं किञ्चिदिव तत्र फलकं दर्शयामि अत्र। तत्र फलके श्लोकार्धभागं वयं पश्यन्तः स्मः। प्रचेतावरुणः पाशी यादसां पतिरपतिः इति। प्रचेताः प्रचेतयति। तत्र प्रकृष्टं चेतः अस्य इति वा द्विधा व्युत्पादनम् उच्यमानमस्ति। प्रचेतयति इति पक्षे तु तत्र कथयति यत् चितिसंज्ञाने ततः असुन् प्रत्ययः औणादिकः। ईदि दधातुः चित् अस् गुणः चेत अस्चेतस् प्र उपसर्गपूर्वक चित् धातोः असुन्। तर्हि अत्र णिच् अपि आगच्छेत्। यतः प्रचेतयति इति कथयति खलु। णिचः लोपः भवति णेरणिति। तत्र प्रकृष्टं चेतः अस्य इति बहुव्रीहौ तु क्लेशः नास्ति। प्रकृष्टार्थे प्र इति पूर्वपदं तत्र प्रयुज्यते। मेदिनीकोशे अस्य उदाहरणं कथयति। प्रचेताः पाशिनि मुनौ न प्रकृष्टहृदि त्रिषु इति। पाशिनि पुणे पाशि निपुणे पुंसि कृष्णे च वाच्यवत् पुस्तकान्तरे पाठभेदः प्रदर्शयति। प्रादिसमासः वा महोदय? प्रकृष्टं चेतः अस्य बहुव्रीहि। बहुरीः बहुरीः। तर्हि पाशी मुनिः प्रकृष्ट हृत् नाम उत्तमं हृदयं यदस्ति तस्मिन् अर्थे। पाश्यर्थे मुन्यर्थे तु न अर्थात् पुल्लिङ्गे भवति। प्रकृष्टहृदर्थे तु त्रिष्वपि लिङ्गेषु भवति इति मेदिनीकोशस्य उदाहरणम्। वरुणः इति अग्रिमं नाम। व्रियते महोदय वृणोति वा। क्षम्यतां महोदय अत्र प्रचेतयति इति हेतुमति अर्थे निच् प्रत्ययः हा, प्रयुक्तः। हा, हा, हा। स्वार्थनिजन्तः तु एषः धातुः अस्ति वा इति पश्यतु एकवारम्। अन्यथा हेतुमण्णिच्। अस्तु। व्रियते वृणोति वा।
व्रियवर्णे इति धातोः कृवृदारिभ्य उनन् अनेन उनन् इति प्रत्ययः भवति। तर्हि वृ उन गुणः वर उन वरुण अणत्वं वरुण इति विश्वकोशे तत्र उक्तं वरुणस्तरुभेदे। हम्म, तरुभेदे अपि वरुणशब्दः प्रयुज्यते। अप्सु नाम जलार्थे प्रतीचिपति सूर्ययोः प्रतीचिपत्यर्थे सूर्यार्थे चापि एषः शब्दः प्रयुज्यते इति भावः। ततः अग्रे कथयति युचि वर्णः नाम युच् प्रत्यये सति औणादि युच् प्रत्ययः यदि क्रियते तर्हि वर्णशब्दः अपि कश्चन श्रूयते वर्णः अपि तत्र अग्रे कथयति वरं वृणन्ति तं देवाः वरदश्च वरार्थिनां धातुर्वै वर्णे प्रोक्तस्तस्मात् वर्णः स्मृतः इति साम्बपुराणम्। साम्बपुराणे वर्णनाम अपि श्रूयते वरुणस्य। तत्रत्यः श्लोकः अपि अत्र प्रदत्तः। अग्रिमं नाम अस्ति पाशी। महोदय क्षम्यतां महोदय, अस्य श्लोकस्य को अर्थः? अर्थः नापेक्षितः, तस्य पर्यायशब्दः तस्मिन् पुराणे अस्ति तावदेव। अर्थः सामान्य एव अस्ति खलु, वरं वृणन्ति तं देवाः नाम वरदश्च वरार्थिनां यस्य सविधे आगत्य वरस्य याचनां कुर्वन्ति ये देवाः। वरदश्च वरार्थिनां यः वरदः अस्ति वरस्य दाता वर्तते धातृवै वर्णे प्रोक्तः। हम्म, तस्मात् वर्णः स्मृतः। इदानीम् अत्र धातुः कः विवक्षितः, अत्र पुराणं द्रष्टव्यम्। तत्रत्यः पूर्वपरतः पूर्वं विद्यमानः प्रसङ्गः क्रमेण अधीयानैः आगन्तव्यं, तदा तत्र ज्ञायते एषः धातुः कः। सामान्यतया श्लोकेन एतत्तु ज्ञायते, तस्मिन् पुराणे वर्णशब्दः वरुणस्य कृते प्रयुक्तः वर्तते तावदेव। अग्रिमः शब्दः अस्- पाशी। तत्र पाशः अस्य अस्ति इति कथयति। पश्यन्तु, इनिः सूत्रं भवति अत इनिठनौ इति। मतुपर्थे इन् प्रत्ययः भवति। पाश इन् पाशिन् भसंज्ञादिकं कृत्वा पाशिन् पाशी पाशिनौ पाशिनः इत्यादीनि रूपाणि अत्र भवन्ति। ततः विश्वकोशस्य उदाहरणं ददाति। पाशी पाशधरे अपतौ इति विश्वः। पाशधरार्थे अपत्यर्थे अपाम्पतिः अपतिः अपतिः नाम तदेव वरुणः अस्मिन् अर्थे अपि भवति। पाशधरः कः इति द्रष्टव्यं। यः कोऽपि पाशं धरति सः पाशधरः इति विवक्षा। पाशं च भवन्तः जानीयुः एव, येन कस्यचित् बन्धनं क्रियते। अथवा स्ववशे क्रियते यः कोऽपि, येन माध्यमेन सः पाशः। अग्रिमः शब्दः अस्ति यादसां पतिः। तत्र यादस् शब्दः अस्ति। तत्र यादः यादसि यादांसि जले ये जीवाः भवन्ति जन्तवः भवन्ति ते यादांसि तानि यादांसि भवन्ति। अग्रे पृथक्तया जलजन्तुपर्यायेषु यादस शब्दः पठिष्यते। तेषां पतिः भवति एषः कः, वरुणः। तर्हि तत्र तत्पुरुषे कृतिबहुलम् इत्यनेन षष्ठ्याः अलुक् भवति। यादसाम् इति इत्यत्र षष्ठी अस्ति खलु, मनसाम् इति वत्।
अस्याः षष्ट्याः अलुक् भवति, तद् यादसां पति अलुक् समासः एषः तत्पुरुषभेदविशेषः। मेदिनीकोशस्य उदाहरणं ददाति, यादसां पति अम्भोधौ। हम्म। समुद्रार्थे अपि यादसां पतिः इति शब्दः अस्ति, अम्भोधिः प्रायः समुद्रः। मेघः, मेघः अपि भवति। हम्म। पश्चिम पश्चिमाशापतावपि, पश्चिमाशापता, कथं पश्चिमाशापतावपि, पश्चिमाशापतावपि कथं विग्रहः स्यात् तस्य? पश्चिम पश्चिम अशापता, अशापतौ, पश्चिम अशापतौ किं विवक्षितं स्यात् न ज्ञायते। पश्यामः एकवारं कोशान्तरमपि। शा पाठभेदं पश्यामि एकवारं। पुस्तकान्तरेऽपि सम्पतिरम्बोधौ पश्चिमाशापतावपि, पश्चिम आशापतौ अपि इति वा विग्रहः कतरि द्रष्टव्यः? ते आशापतिः कोऽपि भवति वा? प्रसिद्धं नाम अस्ति वा? आशा, न, तदपि न पश्यामि। द्रष्टव्यम् इदमपि मान्यः। भवतां कस्यचित् स्पष्टः भवति चेत् वदन्तु। एषः विग्रहः पश्चिम आशापतावपि, अतः एतत् द्रष्टव्यम्। मेदिनीकोशस्य अस्ति, अमरकोशस्य तु नास्ति। लुकितो यादः पतिः इत्यपि, यत्र बहुलम् अलुक् भवति खलु, यदि लुक् भवति तर्हि तु यादः पतिः इत्यपि श्रूयते इति कथयति। यादसां पति अपतिः, अन्तिमं नाम किमुक्तम्? अपतिः वरुणस्य, तस्य विग्रह अपां पतिः, लुकि अपतिः इत्यपि, हा, तथा नास्ति खलु। मूले तु पाठः लुक् सहितः एव दृश्यते, अपतिः। अत एव तत् फुट् नोट् पश्यामि किं कथयति। लुकि अपाम्पतिति मुकुटोक्तमेव युक्तम्। लुकि तु यादः पतिः, अच्छा, यादः पतिः, यादः पतिरपि इत्यत्रापि न। यादः पतिरपति अपि कुत्र अस्ति? अपि तु श्लोके नास्ति खलु। श्लोकद्वयमस्ति, प्रचेता वरुणः पाशे यादसां पतिरपति। अस्तु पश्यामः। लुकि तु यादः पतिः अपीत्यत्र अपि न, यादसां पदृत्यस्य मूलकृत सम्मतत्वेन अपां पदृत्यस्य मूले छन्दोनुरोधादपाठात्। अस्तु, एषः अपाम्पति इति पाठं तत्र मूलस्य प्रतिपादयन् अस्ति, तदेव युक्तम् इति। प्रचेतावरुणः पाशे यादसां पतिरपां पतिः इति। हम्म। अस्तु, परन्तु अस्माकं पुरतः तु यः पाठः दृश्यमानः अस्ति तदादाय तु अपां पतिः इति अलौकिकविग्रहः, ततः षष्ठ्याः अत्र लुक् अपतिः इति भवति इति अत्र अवगन्तव्यम्। इमानि पञ्चवरुणस्य नामानि। ततः इदानीं महोदय क्षम्यतां महोदय, अत्र महोदय फुट्नोट् प्रथमम् इत्ये पाशी निपुणे पुंसि कृष्णे च वाच्यवत्, हम्म, अस्य को अर्थः? वाच्येन अत्र किं विवक्षितं द्रष्टव्यम्। नाम पाशिनिपुणे पुंसि, पाश्यर्थे निपुणार्थे च पुल्लिङ्गे भवति। कृष्णे च वाच्यवत्, वाच्यं किं भवति? वाचकः वाच्यम्। वाच्यं विशेषणं भवति, एवं खलु? न, तथापि न वक्तुं शक्यते।
वाच्यवाचकभावेन अत्र कः वाचकः कश्च वाच्यः विवक्षितः इत्यपि द्रष्टव्यम् इति पुस्तकान्तरे नाम अन्यस्मिन् पुस्तके एवमपि व्याख्या लभ्यते। नाम इत्युक्ते महोदय, क्षम्यतां महोदय, इत्युक्ते प्रचेता इति पाशी इत्यर्थे अपि निपुण इत्यर्थे अपि आम् पुल्लिङ्गे भवति। पुल्लिङ्गे, कृष्णे च कृष्णार्थे वाच्यः। कृष्णार्थे च वाच्यवत् भवति। वाच्यं किं सा अत्र विवक्षा अस्ति, सा अत्र जिज्ञासा अस्ति, तद् ममापि तद् स्पष्टं नास्ति। वाचकः कः वाच्यः कः इति न ज्ञायते। अस्तु, अग्रे नामानि सन्ति। 20 नामानि वातस्य, वायोः। तेषु कानिचन नामानि अद्य पठामि। श्वसनः स्पर्शनो वायुर्मातरिश्वासदा गतिः इति। आम्, तत्र श्वसनः तत्र कथयति, श्वसिति अनेन येन श्वासः सम्भवति। श्वसप्राणने इति धातोः ल्युट् भवति। सम्यक्, ल्युटः यु अवशिष्यते, अनादेशः श्वसन। ततः करणे एषः ल्युट्, यद्यपि भावे परन्तु बहुलग्रहणसामर्थ्यात् करणे अपि सम्भवति। सर्वेषामपि कृतप्रत्ययानां कृते बहुलं प्रवृत्तिः भाष्यकारेण उक्ता अस्ति। अतः श्वस अन श्वसन इति एवं सिद्ध्यति। श्वसनं श्वसिते पुंसि, मेदिनीकोशस्य उदाहरणं। श्वसनं श्वसिते पुंसि, सम्यक्, नाम श्वसितार्थे पुंसि भवति। मारुते मदनद्रुमे, मारुतार्थे अपि भवति, मदनद्रुमे अपि भवति। मदनद्रुमः कः इति द्रष्टव्यं। कामधेनुवत् कामवृक्षः अपि कश्चन अस्ति वा इति द्रष्टव्यम्। एषु एषु अर्थेषु श्वसनशब्दः भवति इति मेदिनीकोशस्य उदाहरणं दत्तम्। महोदय, एते एते सर्वे पुल्लिङ्गे। स्युः। नपुंसके अपि दृश्यते खलु, श्वसनम् इति नपुंसके एव उक्तमस्ति। श्वसितार्थे श्वसनशब्दः पुल्लिङ्गे, मारुतमदनध्रुवे अपि अस्ति इति एषः कथयति। पुंसि तु श्वसितस्य एव उदाहरणं दत्तम्। द्रुमशब्दः अपि पुल्लिङ्गे एव भवति, अतः पुल्लिङ्गे एव स्युः। नपुंसकलिङ्गप्रयोगः एषः कस्मिन् अर्थे तत्तु द्रष्टव्यम्, अथवा सामान्येन कथनं स्यात्। स्पर्शनः अग्रिमं नाम। स्पृशति, वायोः अनुभवः स्पर्शेनैव खलु जायते, अन्यथा तु वायुं द्रष्टुमेव न शक्नुमः। स्पृशस्पर्शने इति धातोः बहुलमन्यत्रापि इति उणादिसूत्रेण युच् प्रत्ययः भवति। विश्वकोशस्य उदाहरणं ददाति। स्पर्शनो मारुते नाम वायोः अर्थे भवति। स्पर्शदानयोः, स्पर्शार्थे दानार्थे च भवति। स्पर्शनं मतम् इति विश्वः। नाम स्पर्शार्थे टच्, तस्मिन् अर्थे दानार्थे तु स्पर्शनम् अर्थात् नपुंसकलिङ्गे भवति। मारुतार्थे तु स्पर्शनः इति पुल्लिङ्गे भवति इति श्लोकेन ज्ञायते। भवतु। वाति, कः वाति, कः अग्रिमशब्दः? वायुः। वागतिगन्धनयोः क्रीवापादि इत्यादि उणादिसूत्रेण ऊण् प्रत्ययः भवति। प्रथमम् एव उणादिसूत्रं भवति। वा उण् आतो युक्चणकृतो हितनेन युगागमः भवति। वा य उ वायु, वायु विभक्तिकार्यं कुर्मश्चेत् वायुः इति रूपं सिद्धं भवति। ततः अग्रिमः शब्दः भवति मातरिश्वा। कथयति, मातरिति सप्तम्यन्तं प्रतिरूपकम् अव्ययम् इत्यपि अत्र योजनीयम्। मातरीति यद्यपि मातृशब्दस्य सप्तमी विभक्तेः एकवचनम् अपि मातरीति भवति, परन्तु
सप्तमी विभक्ति प्रतिरूपकमेतत् अव्ययमपि अस्ति इति कथयति एषः। अतः मातरि नाम तद् अधिकरणशक्तिप्रधानम् अव्ययम् अस्ति, अतः अर्थः स्वीक्रियते अन्तरिक्षे इति। मातरि अर्थात् अन्तरिक्षे, श्वयति सञ्चरति, स मातरिश्वा भवति। अतः मातरि इति उपपदे टु ओष्वी गतिवृद्ध्योः हम्म, कः प्रत्ययः? मातरि श्वी। विचित्रः अस्ति, एषः प्रत्ययमेव न उक्तवान्। न न पूर्वम् उक्तवान् वा? मातरिति सप्तमिन्दुर्गो मातरि अन्तरिक्षे श्वयति सञ्चरति। सम्यक्। टु ओष्वी गतिवृद्ध्योः जनना वर्तते। मातरि श्वयति वर्धते सप्त सप्तकरूप रूपत्वात् श्वन्नुक्षन् हा इति निपातनात् सप्तम्याः अलुक्। ओहो अच्छा। सप्तम्यः अलुक् तु सम्यक्, परन्तु मातरिश्वा इति मातरि इति उपपदे तत्र श्वीधातोः प्रत्ययः अपि वक्तव्यः खलु। कनिन् प्रत्ययः एषः कथयति शब्दकल्पद्रुमकारः। मातरि अन्तरिक्षश्व इति वर्धते वा यद्वा मातरिजनन्यांश इति वर्धते सप्तसप्तकत्वात् इति श्वी श्वन्नुक्षन् इत्यनेन कनिन् प्रत्ययान्तः निपात्यते। सम्यक् सम्यक्, एतेनापि उक्तम्, एतेनापि उक्तं, परन्तु प्रत्यय साक्षात् प्रत्ययः न पठितः, तत्र गत्वा सूत्रं साक्षात् द्रष्टव्यम्। एतेन कनिन् प्रत्ययान्तः एषः शब्दः निपात्यते, निपातनात् सिद्ध्यते। मातरि श्वी कनिन्, कनिनः अन् अवशिष्यते। मातरि श्वी अन्, मातरिष्वन्, शीत्यत्र इलोपः, मातरिष्वन् निपातनेनैव तत् सर्वम्। मातरिष्वन् इति ततः राजन् शब्दस्य यथा रूपाणि भवन्ति तद्वदेव। राजा राजानौ राजानः इतिवत् मातरिष्व मातरिष्वानौ मातरिष्वानः एवं रूपाणि भवन्ति। नाम गतिं करोति मातरि नाम अन्तरिक्षे इति एका व्युत्पत्तिः उक्ता। अपि च अन्या व्युत्पत्तिः उक्ता मातरि नाम जनन्यां श्वयति वर्धते, हम्म, वृद्धिं प्राप्नोति। कः एषः? वायुः। सा का विवक्षा तत्तु द्रष्टव्यम्। हाँ, परन्तु तत्र हेतुः उक्तः सप्तसप्तक रूपत्वात्। एतदपि न जानामि, सप्तसप्तक रूपत्वं किमत्र विवक्षितम्? पुराणप्रसङ्गः अथवा वायुसम्बद्धः कश्चन प्रसङ्गः वा स्यात्, अस्य गूढाभिप्रायः न ज्ञायते, द्रष्टव्यम्। इति द्विधा व्युत्पत्तिः उक्ता। द्विधा व्युत्पत्तावपि श्वन्नुक्षन् इत्यादिना तत्र कनिन् प्रत्ययान्तः अपि च मातरि इत्यत्र सप्तम्याः अलुक् अपि निपात्यते। सप्तम्याः लुक् अपि न भवति। यदि मातरि इति मातृशब्दः स्वीकृतः जनन्यर्थकः, यदि अव्ययं स्वीकृतं विभक्तिप्रतिरूपकं मातरि इति तदा तु अलुकः विषयः एव नास्ति इत्यस्ति विषयः। महोदय स्थलद्वयम् उपपदसमास एव उपपदसमासः एव उभयथा अपि अस्ति। अस्ति। हम्म। ततः सदा गतिः, सदा गतिः अस्य बहुरीः। सम्यक्। वस्तुतः एतादृशसन्दर्भे एतैः व्याख्यातृभिः किञ्चित् विस्तारः न सम्पादकैः विस्तारः करणीयः। यथा अत्र पश्यन्तु, सप्तसप्तकरूपत्वं जनन्यां श्वयति नाम वर्धते, परन्तु जनन्यां सप्तसप्तकरूपत्वं नाम का विवक्षा? यद्यपि तत्र मादृशस्य अज्ञानं कारणं, परन्तु सम्पादकः किञ्चित् फुट्नोट् मध्ये अथवा एवं किञ्चित् लिखति तर्हि सरलता भवति ज्ञातुम्। अथवा इतोपि अत्र विद्वांसः अन्येपि विचारणीयाः, बुद्धिः सह विचारणीयः।
अस्तु। सदा गतिः इत्यत्र कथयति सदा गति सदा गतिर्नाकवातनिर्वाणेषु सदीश्वरे इति कथयति। सदा गतिः इति शब्दः नाक शब्दार्थे, वातार्थे, निर्वाणार्थे, अपि च यः ईश्वरः सत् वर्तते तस्मिन् अर्थे च एषः सदागतिशब्दः प्रयुक्तः वर्तते इति कस्य कोशस्य मेदिनीकोशस्य एका पङ्क्तिः अत्र प्रदत्ता। एवं नामानि कानिचन पठितानि वायोः अग्रिमं श्लोकम् अग्रिमपाठे पठिष्यामः। अद्यतनपाठमादाय कश्चन प्रश्नश्चेत् वदन्तु महोदय। महोदय, पश्चिमदिक्पालकः वरुणः। हा। तत्र पश्चिमाशापतावपि तत्र तदेव ओ कथम् इति आशा, न। आशा नाम दिक्। सम्यक् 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 सम्यक्, भवती सम्यक् गृहीतवती। आशा शब्दः दिक् पर्यायः। हम्म। सम्यक् सम्यक्। पश्चिमा या आशा तस्याः पतिः। पतिः। धन्यवादः, उत्तमम्। महोदय प्रचीतिपति इति अपि तदर्थमेव। प्रचीति इत्युक्ते वेस्टर्न् दिशायां न महोदय? न न, प्राची प्रतीचि। प्रतीचि अर्थात पश्चिम दिक्, पश्चिमदिक्। उदीचि उत्तर, अवाची दक्षिण दिक्। प्राच्यै नमः, प्रतीच्यै नमः, उदीच्यै नमः, अवाच्यै नमः इति देवपूजा विधानेषु दिक् पूजनं क्रियते। जी सम्यक्। एतदपि विचारणीयं। किं नाम पश्यन्तु, मातरिति सप्तम न, एतद् कुत्र जनन्यां श्वयति वर्धते सप्तसप्तकरूपत्वात्। एतत् किम् अस्ति तद् मया न ज्ञातम्। अस्तु, भवतां स्फुरति किमपि तर्हि पश्चात् वदन्तु। अन्यथा तर्हि अग्रे यथा ज्ञानवर्धनं भवति तदा वा ज्ञास्यते। ज्ञानवर्धनम् अत्र अन्यत् किमपि नास्ति। शब्दार्थः वक्तुं शक्यते, परन्तु अत्र अभिप्रायार्थः कः? सप्तसङ्ख्याकाः के, पुनः सप्तक रूपाणि सप्तकानि इमानि कानि, कः प्रसङ्गः, एवं सर्वं जिज्ञासा अत्र जायन्ते। तदर्थं कश्चन पुराणप्रसङ्गः वा स्यात् अथवा ऐतिह्यं वैदिकं वा स्यात् द्रष्टव्यं। मम उपस्थितं सद्यः नास्ति। अन्यः कोऽपि प्रश्नः? नमस्कारः महोदय। अत्र वरुणस्य अपरः नाम जम्बूकः इत्यपि श्रुतम्। जम्बूकः इति वा? जम्बूकः इति फलमपि अस्ति। अग्रिमश्लोके आगच्छेत् वा इति पश्यामः। पश्यामि एकवारम्। अन्येपि श्लोकाः सन्ति खलु। बृहदश्वो गन्धो गन्धो नमस्ते झञ्झावातस्य वृष्टिकः। अत्र विद्यमानेषु श्लोकेषु तु जम्बूक इति नाम न दृश्यते, तथापि जम्बू दीर्घ ऊकारः खलु, जम्बूकः। जम्बूकः इत्यस्य तु शृगालार्थः अस्ति। वरुणार्थे भवत्या कुत्र जम्बूकशब्दः पठितः? श्रीमन्नारायणीयम् इति ग्रन्थः अस्ति किल, तत्र रेफरेन्स् अस्ति। इदानीं मोनियर् विलियम्स् डिक्शनरी मध्ये अपि अस्ति। अस्ति वा? स्यात् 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 स्यात्। यदि उदाहरणं तथा अस्ति तर्हि दत्तं स्यात्। अमरकोशे अत्र तु न दृश्यते एषु श्लोकेषु। भवितुमर्हति कस्मिंश्चित् ग्रन्थान्तरे पर्यायशब्दः भवितुमर्हति, द्रष्टव्यं तर्हि। धन्यवादः। तर्हि मङ्गलं कुर्मः। अस्तु, अन्यप्रश्नाः पश्चादपि आयान्ति, स्पष्टीकरणानि वा भवन्ति, तर्हि समूहे विचारयामः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य अस्माकं क्रमे षष्टितमः एषः पाठः, एकषष्टितमश्च श्लोकः सम्पन्नतां गतः। अग्रिमवासरे अग्रिमं श्लोकमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। शुभदिनं। नववर्षस्य च शुभकामनाः।